आदिरोगान् सततानुषक्तान् अशेषकाय प्रसृतान् शेषान् औत्सुक्यमोहारतिदान् जघान यो पूर्ववैद्याय नमोऽस्तु तस्मै. आहार विधी विशेष आयतनानि चरक संहिता रसविमान अध्याय. तत्र खलु इमानि अष्टौ आहार विधि विशेष आयतनानि भवन्ति तद्यथा प्रकृति करण संयोग राशि देश काल उपयोग संस्था उपयोक्त्रा अष्टमानि भवन्ति. प्रकृति तत्र प्रकृतिः उच्यते स्वभावः यः सः पुनः आहार औषधद्रव्याणां स्वाभाविको गुरुवादिगुणयोगः तद्यथा माशमुद्गयोः शूकर एरणयोः च. करण करणं पुनः स्वाभाविकानां द्रव्याणाम् अभिसंस्कारः. संस्कारो हि गुणान्तराधानम् उच्यते. ते गुणाः तोयसन्निकर्ष शौच मंथन देश काल वासन भावनादिभिः ते काल प्रकर्ष भाजनादिभिश्च अभिधीयन्ते. संयोग संयोगः पुनः द्वयोः बहुनां वा द्रव्याणां संहति भावः. सः विशेषम् आरभते यं पुनः नैकैकशः द्रव्याणाम् आरभन्ते तद्यथा मधुसर्पिषोः मधुमत्स्यपयसा च संयोगः. राशि राशिस्तु सर्वग्रह परिग्रह मात्रा मात्र फलविनिश्चयार्थः. तत्र सर्वस्य आहारस्य प्रमाणग्रहणेन एकपिण्डेन सर्वग्रहः. परिग्रहः पुनः प्रमाणग्रहणम् एकैकत्वेन आहारद्रव्याणां. सर्वस्य हि ग्रहः सर्वग्रहः सर्वतः च ग्रहः परिग्रहः उच्यते. देशः पुनः स्थानं स द्रव्याणाम् उत्पत्तिप्रचारौ देशसात्म्यं च आचष्टे. कालो हि नित्यगः अवस्थिकश्च. तत्र अवस्थिकः विकारम् अपेक्षते. नित्यगस्तु ऋतुसात्म्यापेक्षः. उपयोगसंस्था तु उपयोगनियमः सः जीर्णाजीर्णलक्षणोपेक्षः. उपयोक्ता पुनः यः तम् आहारम् उपयुङ्क्ते यदायत्यम् औपसात्म्यम् इति अष्टौ आहार विधिविशेष आयतनानि व्याख्यातानि भवन्ति.